ज्वाला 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 जाल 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 प्रवाल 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 स्तबकित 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 शिरसः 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 नाभिं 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 आवालयन्त्यः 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 सिक्ताः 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 रक्त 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 अम्बुपूरैः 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 शकलितवपुषां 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 शात्रव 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 अनीकिनीनाम् अनीकिनीनाम् अनीकिनीनां चक्र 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 आक्रीड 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 प्ररूढा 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 भुजगशय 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 भुज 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 उपघ्न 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 निघ्न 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 प्रचाराः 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 पुष्यन्त्यः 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 कीर्तिपुष्पाणि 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 अरकनकलताः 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 प्रीतये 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 वह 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 प्रथन्ताम् प्रथन्तां प्रथन्तां ज्वाला ज्वाल ज्वाला जाल ज्वाला जाल प्रवाल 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 स्तबकितशिरसो स्थबकितशिरसो स्थबकितशिरसो नाभिमावालयन्त्यः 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 सिक्तारक्ताम्बुपूरैः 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 शकलितवपुषाम् शकलितवपुषां शकलितवपुषां शात्रवानीकिनीनाम् शात्रवानीकिनीनां शात्रवानीकिनीनां चक्राक्रीडप्ररूढा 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 भुजगशय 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 भुजोपघ्न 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 निघ्नप्रचाराः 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 पुष्यन्त्यः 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 कीर्तिपुष्पाणि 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 अरकनकलताः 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 प्रीतये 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 वः प्रथन्ताम् वः प्रथन्तां वः प्रथन्तां ज्वालाजालप्रवालस्तबकितशिरसो नाभिमावालयन्त्यः ज्वालाजालप्रवालस्तबकितशिरसो नाभिमावालयन्त्यः ज्वालाजालप्रवालस्तबकितशिरसो नाभिमावालयन्त्यः
सिक्तारक्ताम्बुपूरैः शकलितवपुषां शात्रवाणीकिनीनाम् सिक्तारक्ताम्बुपूरैः शकलितवपुषां शात्रवाणीकिनीनाम् सिक्तारक्ताम्बुपूरैः शकलितवपुषां शात्रवाणीकिनीनाम् चक्राक्रीडप्ररूढा भुजगशयभुजोपघ्ननिघ्नप्रचाराः चक्राक्रीडप्ररूढा भुजगशयभुजोपघ्ननिघ्नप्रचाराः चक्राक्रीडप्ररूढा भुजगशयभुजोपघ्ननिघ्नप्रचाराः पुष्यन्त्यः कीर्तिपुष्पाणि अरकनकलताः प्रीतये वः प्रथन्ताम् पुष्यन्त्यः कीर्तिपुष्पाणि अरकनकलताः प्रीतयेव प्रथन्ताम् पुष्यन्त्यः कीर्तिपुष्पाणि अरकनकलताः प्रीतयेव प्रथन्ताम् ज्वालाजालप्रवालस्तवकितशिरसो नाभिमावालयन्त्यः सिक्तारक्ताम्बुपूरैः शकलितवपुषां शात्रवाणीकिनीनाम् चक्राक्रीडप्ररूढा भुजगशयभुजोपघ्ननिघ्नप्रचाराः पुष्यन्त्यः कीर्तिपुष्पाणि अरकनकलताः प्रीतये वः प्रथन्ताम्